अथ चतुर्दशो अध्याय गुणत्रय विभाग योगः। श्री भगवान उवाच परम भूय प्रवक्ष्यामि ज्ञानानां ज्ञानम् उत्तमम् अथ ज्ञात्वा मुनयः सर्वे परां सिद्धिम् इतो गताः। इदं ज्ञानम् उपाश्रित्य मम साधर्म्यम् आगताः सर्गे अपि न उपजायन्ते प्रलये न व्यथन्ति च। मम योनिः महत् ब्रह्म तस्मिन् गर्भं दधामि अहं संभवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेयः मूर्तयः सम्भवन्ति याः तासां ब्रह्म महत्योनिः यहं बीजप्रदः पिता। सत्वं रजः तमः इति गुणाः प्रकृतिसम्भवा निबध्नन्ति महाबाहो देहे देहिनम् अव्ययम्। तत्र सत्वं निर्मलत्वात् प्रकाशकम् अनामयम् सुखसंगेन बध्नाति ज्ञानसंगेन च अनग्। रजो राग आत्मकम् विद्धि तृष्णा संग समुद्भवम् तत् निबध्नाति कौन्तेय कर्मसंगेन देहिनम्। तमः तु अज्ञानजम् विद्धि मोहनम सर्वदेहिनाम प्रमाद आलस्य निद्रा भी तत् निवधनाति भारत। सत्वम सुखे संजयति रजः कर्मणि भारत ज्ञानम आवृत्य तु तमः प्रमादे संजयति उत। रजः तमः च अभिभूय सत्वं भवति भारत। रजः सत्वं तमः च एव तमः सत्वं रजः तथा। सर्वद्वारेषु देहेऽस्मिन् प्रकाश उपजायते ज्ञानं यदा तदा विद्यात् विवृद्धं सत्वम् इति उत। लोभः प्रवृत्तिः आरम्भः कर्मणाम् अस्मा स्पृहा रजः एतानि जायन्ते विवृद्धे भरतऋषिव। अप्रकाशो अप्रवृत्तिः च प्रमादो मोह एव च तमः एतानि जायन्ते विवृद्धे कुरु नन्दन। यदा सत्वे प्रवृद्धे तु प्रलयं याति देहभृत् तदा उत्तम विदाम लोकान् अम्लान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसंगीषु जायते तथा परलीनः तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्य आहुः सात्विकं निर्मलं फलं रजसः तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्वात् संजायते ज्ञानं रजसो लोभ एव च प्रमाद मोहौ तमसो भवतो अज्ञानम् एव च। ऊर्ध्वं गच्छन्ति सत्वस्था मध्ये तिष्ठन्ति राजसा जघन्यगुणवृत्तिस्था अधो गच्छन्ति तामसा। न अन्यं गुणेभ्यः कर्तारं यदा द्रष्टा अनुपश्यति गुणेभ्यः च परं वेत्ति मत्भावं सो अधिगच्छति। गुणान् एतान् अतीत्य त्रीन् देहि देह समुद्भवान् जन्म मृत्यु जरा दुःखैः
विमुक्तो अमृतम अश्नुते। अर्जुन उवाच कैलिंगे त्रीन गुणान एतान अतीतो भवति प्रभो किम आचारः कथ च एतान त्रीन गुणान अति वर्तते। श्री भगवान उवाच प्रकाशम च प्रवृत्तिम च मोहम एव च पांडव न द्वेष्टि संप्रवृत्तानि न निवृत्तानि कांक्षति। उदासीन बत आसीनो गुणैः यो न विचाल्यते गुणा वर्तन्ते इति एव यो अवतिष्ठति न इंगते। सम दुख सुख स्व अस्थ सम लोष्ट अस्म कांचन तुल्य प्रिय अप्रियो धीर तुल्य निंदा आत्म संस्तुति। मान अपमानयो तुल्य तुल्यो मित्र अरिपक्षयो सर्व आरंभ परित्यागी गुण अतीत स उच्यते। माम च यो अभिविचारेण भक्तियोगेन सेवते सह गुणान समतीत्य एतान ब्रह्म भुवाय कल्पते। ब्रह्मनो हि प्रतिष्ठा अहम् अमृतस्य अव्यस्य च शाश्वतस्य च धर्मस्य सुखस्य एकांतिकस्य च। ओम तत्सत इति श्रीमद् भगवत गीतासु उपनिषत्सु ब्रह्म विद्यायाम योगशास्त्रे कृष्ण अर्जुन संवादे गुणत्रय विभाग योगो नाम चतुर्दशो अध्यायः।